ओम श्री परमात्मने नमः। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता श्रीमद्भगवद्गीता अथ षष्ठोऽध्यायः। अथ षष्ठोऽध्यायः। श्रीभगवानुवाच श्रीभगवानुवाच अनाश्रितः कर्मफलम् अनाश्रितः कर्मफलम् कार्यं कर्म करोति यः कार्यं कर्म करोति यः स सन्न्यासी च योगी च स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः न निरग्निर्न चाक्रियः यं सन्न्यासमिति प्राहुर् यं सन्न्यासमिति प्राहुर् योगन्तं विद्धि पाण्डव योगन्तं विद्धि पाण्डव नैह्यसन्न्यस्तसङ्कल्पो नैह्यसन्न्यस्तसङ्कल्पो योगी भवति कश्चन योगी भवति कश्चन आरुरुक्षोर्मुनेर्योगं आरुरुक्षोर्मुनेर्योगं कर्म कारणमुच्यते कर्म कारणमुच्यते योगारूढस्य तस्यैव योगारूढस्य तस्यैव शमः कारणमुच्यते शमः कारणमुच्यते यदा हिनेन्द्रियार्थेषु यदा हिनेन्द्रियार्थेषु न कर्मस्वनुषज्जते न कर्मस्वनुषज्जते सर्वसङ्कल्पसन्न्यासी सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते योगारूढस्तदोच्यते उद्धरेदात्मनात्मानम् उद्धरेदात्मनात्मानम् नात्मानमवसादयेत् नात्मानमवसादयेत् आत्मैव ह्यात्मनो बन्धुर् आत्मैव ह्यात्मनो बन्धुर् आत्मैव रिपुरात्मनः आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य जितात्मनः प्रशान्तस्य परमात्मा समाहितः परमात्मा समाहितः शीतोष्णसुखदुःखेषु शीतोष्णसुखदुःखेषु तथा मानापमानयोः तथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी युक्त इत्युच्यते योगी समलोष्टाश्मकाञ्चनः समलोष्टाश्मकाञ्चनः सुहृन्मित्रार्युदासीन सुहृन्मित्रार्युदासीन मध्यस्थद्वेष्य बन्धुषु मध्यस्थद्वेष्य बन्धुषु साधुष्वपि च पापेषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते समबुद्धिर्विशिष्यते योगी युञ्जीत सततम्
योगी युञ्जीत सततम् आत्मानं रहसि स्थितः आत्मानं रहसि स्थितः एकाकीयत चित्तात्मा एकाकीयत चित्तात्मा निराशीरपरिग्रहः निराशीरपरिग्रहः